त्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कारकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 10मः पाठः गतपाठः प्रवृत्तः। अस्मिन् 10मे पाठे तत्र अकर्मकधातुभिर्योगे देशः कालो भावो गन्तव्यो ध्वाचकर्मसंज्ञक इति वाच्यम् इति वार्तिके तत्र इति वार्तिकस्य व्याख्याने तत्र अत्यन्तसंयोगार्थम् इदं सूत्रं भवति इति पठितम्। अनत्यन्तसंयोगार्थे तु कालवाचकात् वा अध्ववाचकात् वा कालाध्वनोरत्यन्तसंयोगे इत्यनेन एव तत्र सिद्धा कर्मत्वं सिद्धं भवति। ततः तत्र अधिकरणत्वम् अपि भवति पक्षे। अतः कुरुषु स्वपिति कुरून् स्वपिति इत्यादीनि उदाहरणानि अन्यानि अपि सम्भवन्ति इति अस्माभिः तत्र व्याख्यायां पठितम्। ततः शेखरस्थाः नाम उद्ग्रन्थस्थाः शेखरवाक्यपदीयस्थाः अपि केचन विचाराः व्याख्यायां श्रुताः। तदनन्तरं गतिबुद्धिप्रत्यवसानार्थशब्दकर्माकर्मकाणामणिकर्तासरणम् इति यत् सूत्रं वर्तते तत् सूत्रम् अस्माभिः पठितुमारब्धम्। अस्य सूत्रस्य अर्थः सर्वादौ अस्माभिः दृष्टः। तत्र गत्याद्यर्थानां शब्दकर्मणाम् अकर्मकाणां च अणौ यः कर्ता अर्थात् अण्यन्तावस्थायां यः कर्ता सः अणौ कर्म स्यात्। नाम अण्यन्तावस्थायां सः कर्ता कर्मत्वं प्राप्नोति, कर्म भवति। कर्मत्वात् तत्र कर्मणि द्वितीया इत्यनेन द्वितीया च भवति इति अस्माभिः तत्र पठितम्। ततः गत्यर्थकस्य उदाहरणं दृष्टं। शत्रून् अगमयत् स्वर्गम्। अत्र ण्यन्तावस्थायां शत्रवः स्वर्गं अगच्छन् इति वाक्यं भवति। तद् वाक्यम् ण्यन्ततया इत्थं परिवर्तितं भवति। तत्र कर्तारः शत्रवः ये सन्ति ते ण्यन्तावस्थायां कर्म सम्पद्यन्ते, कर्मत्वं तेषां भवति इति भावः। तदनन्तरं सूत्रे बुद्ध्यर्थः अग्रिमः दृष्टः। तस्य उदाहरणं वेदार्थं स्वान् अवेदयत्। स्वे वेदार्थम् अविदुः इति अत्र अण्यन्तावस्था वाक्यं भवति। परन्तु अण्यन्तावस्थायां तु अण्यन्तावस्थायां यः कर्ता ये कर्तारः स्वे ते अण्यन्तावस्थायां कर्मत्वं प्राप्नुवन्ति। स्वान् अवेदयत्, वेदार्थं स्वान् अवेदयत्। तत्र प्रथमे उदाहरणे द्वितीये वा उदाहरणे सर्वत्र हरिः एव प्रयोजककर्ता सर्वत्र वर्तते। ततः आशयच्च अमृतं देवान् इति। तत्र देवाः अमृतम् आश्नन् इति अण्यन्तावस्थायां वाक्यं भवति। अस्मिन् अण्यन्ते वाक्ये यः कर्ता अथवा ये कर्तारः देवाः
ते ण्यन्तावस्थायां कर्मत्वं प्राप्नुवन्ति। एवं खलु। ततः अध्यापयत् आम्, इतः अग्रे तु इदानीं दृष्टमेवं वर्तते। नाम प्रत्यवसानार्थं यावत् अस्माभिः उदाहरणानि दृष्टानि, प्रत्यवसानार्थं तत्र भक्षणम्। इदानीम् अग्रे शब्दकर्मार्थे उदाहरणं द्रष्टव्यं वर्तते। शब्दकर्मार्थं धातुम् आदाय गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। वेदार्थं स्वानवेदयदिति तत्र उक्तं बुद्ध्यर्थधातोरुदाहरणमिदं। स्वशब्दः आत्मीयपरः स्वे स्वकीया विधिप्रमुखा वेदार्थम् अविदुः तान् हरिः वेदार्थम् अवेदयत् इत्यर्थः। अत्र स्वेषां प्रयोज्यकर्तॄणां कर्मत्वम् आशयच्च अमृतं देवान् इति। शब्दकर्मणः उदाहरणं तत्र दोषः आसीत्। प्रत्यवसानार्थस्य उदाहरणमिति वक्तव्यम् इति गतपाठेऽपि उक्तमेव। तदनन्तरं देवाः अमृतम् आश्नन् तान् हरिराशयदित्यर्थः इति। एतावांश्च भागः व्याख्यायाः एतावत्पर्यन्तश्च भागः व्याख्यायाः अपि गतपाठे पठितः। अयं कारकप्रकरणस्य दशमः पाठः अभूत्। अधुना तावत् प्रकरणस्यास्य अस्माकं क्रमे तत्र 11 पाठः आरब्धो भवति। तत्र 11 अस्मिन् पाठे अग्रे पठनीयम् अस्ति। व्याख्याता कथयति वेदमध्यापयद्विधिम् इति। तदेव श्रीहरिः विधिं वेदम् अध्यापयत्। अत्र व्याख्याता कथयति शब्दकर्मणः उदाहरणम् एतत्। अधुना सम्यक् उक्तम्। एतेनैव ज्ञायते शब्दकर्मणः उदाहरणम् एतदिति कथयन् अस्ति। तर्हि पूर्वं शब्दकर्मणः उदाहरणमिति यदुक्तं तत्र दोषोऽभूत्, सः परिष्करणीयः। ते च दोषाः सामान्येन भवन्ति एव। व्याख्यातारो वा भवन्तु, अध्येतारो वा भवन्तु, मानवः यः कोऽपि वा भवतु, दोषं तु आचरत्येव। अस्तु, परन्तु परिष्कारः मानवस्य हस्ते भवति। मानवेतरप्राणिनां हस्ते परिष्कारः न भवति। कुतः? परिष्कारबुद्धेरभावात्। अस्तु, अग्रे उक्तं विधिः ब्रह्मा वेदमधीतवान्। नाम विधिः अर्थात् ब्रह्म। विधिः इत्यनेन ब्रह्म इति उच्यते। अत्र ब्रह्मा वेदम् अधीतवान् इति। अधीतवान् नाम तत्र लङ् लकारः नाम भूतकालः खलु। अधीतवान् अथवा अध्ययीता इति भूतकालस्य तत्र क्रिया द्रष्टव्या अण्यन्तावस्थायां। तं हरिः अध्यापयत्। हरिः तम् अध्यापयत्। इदानीं हरिः तत्र नैव ब्रह्मा तत्र अथवा विधिः अर्थात् ब्रह्म। विधिः तत्र अण्यन्तावस्थायां कर्ता आसीत्। अण्यन्तावस्थायां तस्य कर्मत्वं सम्पद्यते। प्रयोज्यकर्ता भवति सः अण्यन्तावस्थायां। प्रयोजककर्ता तु हरिः वर्तते। एवमेव आचार्यः छात्रं पाठम् अध्यापयत्। एवम् अन्यानि अपि वाक्यानि अत्र चिन्तनीयानि। इतोपि ग्रन्थे दत्तानि उदाहरणानि विहाय 10 उदाहरणानि इतोपि यदि वयं कारकेषु चिन्तयिष्यामः सर्वत्रापि, तदा अस्माकं भाषायां सौष्ठवं वर्धिष्यते। अथवा प्रयोगवेलायां तानि वाक्यानि अस्माकं
अथवा अयं पठितः नियमः अस्माकं व्यवहारे उपस्थितः भविष्यति। समीचीनं। कथयति अत्र प्रयोज्यकर्तुर्विधेः कर्मत्वं तदुक्तमेव, नाम प्रयोज्यकर्ता विधिः भवति, अतः तस्य कर्मत्वं भवति। अग्रे कथयति आसयत्सलिले पृथ्वीमिति। इदानीं तदेव कथयति अकर्मकस्य उदाहरणं मूले उक्तं खलु शब्दकर्मा कर्मकाणाम् अकर्मकधातोः उदाहरणम् अथवा अकर्मकक्रियायाः उदाहरणमिदं। कथयति सलिले पृथ्वी आस्ते इति कथयति। जले पौराणिकप्रसङ्गानुसारं स्वयं आस्ते इति अपि कदाचित् भवेत्। कस्याश्चित् नाम पृथ्वी इति स्यात्, सा स्वयम् आस्ते, अथवा सूर्यादिग्रहाणाम् आकर्षणकारणात् सा कस्मिंश्चित् अर्थविशेषे आस्ते इति उच्यमाना स्यात्, अथवा पौराणिकप्रसङ्गानुसारम् अत्र सङ्गतिः द्रष्टव्या। सलिले पृथ्वी आस्ते तां हरिः आसयत्। आस उपवेशने भवति धातुः, उपवेशनार्थे भवति। आस उपवेशने अदित्, अत् इति यस्य सः अदित् अस्तु। हरिरासयदित्यर्थः। कथयति अत्र पृथिव्याः प्रयोज्यकर्त्र्याः कर्मत्वम्। एवं खलु अण्यन्तावस्थायां पृथ्वी अत्र कर्तृरूपा वर्तते, सा अण्यन्तावस्थायां कर्मत्वं प्राप्नोति। अतः आसयत् सलिले पृथ्वीं, सलिलं तत्र आधारभूतं वर्तते, अतः सप्तमी तत्र। सप्तम्याः विषये च यथाक्रमम् अग्रे पठिष्यते एव। एवं खलु यः सः मे हरिर्गतिः। व्याख्याता कथयति यः सः मे हरिर्गतिरिति प्रतिवाक्यम् अन्वयः। अयमन्वयः आरम्भे नाम उदाहरणानाम् आरम्भे अपि स्मारितः आसीत्, परन्तु इत्थमेव सर्वत्र अस्माभिः अन्वयः अवगन्तव्यः। एवं खलु अग्रे कथयति वार्तिकमस्ति अग्रे। तत्र नीवह्योर्न इत्यस्ति उदाहरणं। सम्यक्। तत्र णीयप्रापणे व्याख्याता कथयनस्ति वः प्रापणे इत्यनयोः ण्यन्तयोः प्रयोज्यकर्तुः गतिबुद्धिः इत्युक्तं न इति वक्तव्यम् इत्यर्थः। इति वार्तिकस्य अर्थः उच्यमानः अस्ति। नीवह्योर्न नाम नीच वहिश्च नीवहि नीवहि तयोः नीवह्योः इति षष्ठीविभक्तेः द्विवचनान्तम् इदं रूपं वर्तते न इति। एवं खलु पुनः व्याख्यायामर्थः पठ्यताम्। णीयप्रापणे वः प्रापणे इत्यनयोः ण्यन्तयोः प्रयोज्यकर्तुः गतिबुद्धि इत्युक्तं, गतिबुद्धिवर्तवसानार्थ इत्यादिना यदुक्तं न इत्युक्तं नेति वक्तव्यम् इत्यर्थः। इत्युक्तं न भवति इति अर्थः। एवं खलु नाम गतसूत्रेण अत्र प्राप्तिः जायमाना स्यात्, अतः अत्र निषेधः कृतः वा न वा? यतोहि काचित् गतिः अत्र जायमाना अस्ति।
खलु। अतः गत्यर्थकत्वात् गतिबुद्धिप्रत्यवसानार्थ इत्यनेन अण्यन्तावस्थायां विद्यमानः कर्ता अण्यन्तावस्थायामपि कर्मत्वं प्राप्नुवन् स्यात् तन्मा भूत्। एतद् धातु द्वयसम्बद्धः कर्ता यः वर्तते अण्यन्तावस्थायां सः अण्यन्तावस्थायां कर्मत्वं न प्राप्नुयात्। तस्य करणत्वं भवति इति अस्माभिः उदाहरणं पठिष्यते तदा ज्ञास्यते। कथयति नाययति वाहयति वेति मूले अवलोक्यतां नाययति वाहयति वा भारं भृत्येन इति अग्रे अत्र पूर्णविरामः स्थापयितुं शक्यः। तत्र यदि भवतां पुस्तके अस्ति पूर्णविरामः तर्हि तु क्लेशः नास्ति। अस्तु, तत्र वाक्यद्वयं सम्भवति। णीयपरापणे इति धातोः योगे नाययति भारं भृत्येन वाहयति भारं भृत्येन इति च अपरं वाक्यं भवति। सम्यक् व्याख्याता कथयति भृत्यो भारं नयति वहति वा तं प्रेरयति इत्यर्थः। एवं खलु इति भावः। तर्हि तत्र भृत्यः भारं नयति भृत्यः भारं वहति इत्यत्र इति वाक्यद्वये अपि भृत्यः कर्ता भवति। अण्यन्तावस्थायां तस्य प्रयोज्यकर्तृत्वं भवति। प्रकृतिरणीय इति प्रापणं वह इति प्रापणम् उभयोः अपि प्रापणार्थः वर्तते। प्रापणमपि कश्चन गतिविशेषः भवति इति कृत्वा गत्यर्थकेषु अनयोः अन्तर्भावात् गतिबुद्धिप्रत्यवसानार्थशब्दकर्माकर्मकाणामणिकर्तासणो इत्यनेन सूत्रेण भृत्यस्य कर्मत्वं प्राप्तं भवति। परन्तु तद् नीवह्योर्न इत्यनेन वार्तिकेन निषिद्धं भवति। एवं खलु। अतः सः भृत्यः अत्र प्रयोजककर्ता ण्यन्तावस्थायां कश्चन अध्याहार्यः। एवं खलु। स्वामी भृत्येन भारं नाययति स्वामी भृत्येन भारं वाहयति इति। एवं खलु। तर्हि अत्र तदेव यः वर्तते भृत्यः सः अत्र नाम प्रयोज्यकर्तृरूपः। नाययति कः स्वामी वाहयति कः स्वामी। अतः क्रियया भृत्यः अनुक्तः भवति। अतः अनुक्तत्वात् तस्मिन् कर्तृकरणयोस्तृतीया इत्यनेन तृतीया विभक्तिः उच्यते। अतः नाययति भारं भृत्येन वाहयति भारं भृत्येन इति एवं रीत्या तत्र प्रयोगः कर्तव्यः। कथमत्र तृतीया स्यात् इति इतोपि कथयति व्याख्यातारमपि अतः अत्र पश्यामः। कथयति अत्र प्रयोज्यकर्तुः भृत्यस्य णिच् प्रकृत्यर्थं नयनं वहनं च प्रति कर्तुः प्रयोजकव्यापारं प्रति कर्मत्वे निवृत्ते नाम एतेन कर्मत्वं निवृत्तं भवति। गतिबुद्धिः इत्यादिना प्राप्तं कर्मत्वं नीवह्योर्न इति निषेधेन निवृत्तं भवति। कस्य भृत्यस्य णिच् प्रकृत्यर्थं प्रति कर्तृत्वस्य एव निरपवादत्वेन अवस्थानात् तृतीया बोध्या। एवं खलु। णिच् प्रकृत्यर्थं प्रति कर्तृत्वेन णिच् प्रकृतिः या वर्तते नायि वाहि इति
नी धातोः णिच् यदि क्रियते नायि इति धातुः सम्पद्यते। वः धातुः क्रियते चेत् वाहि इति णिजन्तः धातुः च सम्पद्यते। अतः तं णिच् प्रकृत्यर्थं प्रति कर्तृत्वमेव अस्य भवति। कस्य? भृत्यस्य। परन्तु अनुक्तत्वं भवति। यतोहि नाययति कः? प्रयोजककर्ता, स्वामी। सम्यक्। अतः प्रकृते अनुक्तत्वात् तत्र तृतीया विभक्तिः बोध्या। केन? कर्तृकरणयोस्तृतीया। अनुक्ते कर्तरि एव तेन तृतीया विभक्तिः उच्यते। परन्तु कर्तृत्वम् अस्य वर्तते एव अत्र, यतोहि कर्मत्वं यत् प्राप्यमाणमासीत् तद् नीवह्योर्न इत्यनेन निषिद्धम् अभूत्। तस्य निषेधः सञ्जातः। अतः अग्रे उक्तं यद्यपि नीवह्योः प्रापणमर्थः, एवं खलु, अनयोः द्वयोरपि धात्वोः प्रापणम् इति अर्थः वर्तते। उक्तं खलु अणीयप्रापणे, वः प्रापणे कथयति। तथापि गत्यनुकूलव्यापारार्थके प्रापणे, नाम गतिजनकक्रियार्थके प्रापणे गतिर्विशेषणत्वेन प्रविष्टतया गत्यर्थकत्वात् प्राप्तिरिति भावः। एवं खलु। गत्यर्थ नाम प्रापणमपि गतिविशेष एव इति कृत्वा गत्यर्थे अन्तर्भावात् प्रकृते गतिबुद्धि इत्यादिना सूत्रेण प्रयोज्यकर्तुः अनयोः द्वयोः धातोः प्रयोज्यकर्तुः कर्मत्वं प्राप्तं भवति। परन्तु तस्य कर्मत्वस्य निषेधः अत्र उच्यते इति भावः। सम्यक्। अतः तृतीया एव तत्र भवति इति भावः। एवं खलु। ततः अग्रे पुनः अत्र वार्तिकमस्ति। इदं वार्तिकं पठनीयं। व्याख्याता इङ्गितं करोति नियन्तृकर्तृकस्य वहेर्निषेधः इति मूले उक्तं। नियन्तृकर्तृकस्य वहेर्निषेधः इति। नियन्ता कर्ता यस्य सः नियन्तृकर्तृकः तस्य नियन्तृकर्तृकस्य वहेः नाम वः प्रापणे इति धातोः अनिषेधः, न निषेधः, अनिषेधः इति। एवं खलु। नाम यदि वः यः धातुः वर्तते अथवा वः धातुना या क्रिया ज्ञायते, प्रापणक्रिया, तस्याः क्रियायाः कर्ता यदि कश्चन नियन्त्रकः वर्तते, कथं न तत् उदाहरणे स्पष्टीभविष्यति। कस्यचित् नियन्त्रकः वर्तते नाम कञ्चन नियन्त्रणे स्थापयति। तर्हि अण्यन्तावस्थायां विद्यमानः कर्ता अण्यन्तावस्थायां कर्म भवत्येव, तस्य कर्मत्वस्य निषेधः नीवह्योर्न इत्यनेन न भवति इति भावः। नाम नीवह्योर्न इति वार्तिकेन तत्र कर्मसंज्ञायाः निषेधः यः उक्तः, कर्मत्वस्य यः निषेधः उक्तः, तस्य निषेधस्यापि अयं निषेधः वर्तते। अर्थात् कर्मत्वं भविष्यत्येव इति भावः। अस्तु, व्याख्याता किं कथयति पश्यामः। एवञ्च तत्र प्रयोज्यकर्तुः उक्तस्य नीवह्योर्न इति निषेधस्य अभावे सति प्रयोज्यस्य कर्मत्वं वक्तव्यमिति फलितं। वाहयतीति मूले द्रष्टव्यं। वाहयति रथं वाहां सूतः इति अस्ति। एवं खलु। तत्र
वाहयति रथं वाहान् सूतः। कोऽर्थः? अर्थात् सूतः नाम सारथिः यः वर्तते सः अश्वानां माध्यमेन रथं वाहयन् अस्ति, प्रापयन् अस्ति इति। अत्र अश्वानां नियन्त्रकः वर्तते सूतः। वाहः अर्थात् अश्वः। व्याख्याता कथयति पश्यन्तु। वाहाः अश्वाः वहन्ति, वहन्ति इति वाहाः, एकवचने वहति इति वाहः। एवं खलु कथयति, तान् सूतः प्रेरयति इत्यर्थः। नाम तान् वाहान् एषः सूतः प्रेरयति। नियन्ता प्राजिता यन्ता सूतः क्षत्ता च सारथिः इति अमरः इति अमरकोशे उक्तम् अस्ति। सम्यक् कथयति, वहन्ति बलिवर्दाः यवान् वाहयति बलिवर्दां देवदत्तः इति भाष्योदाहरणात् नियन्ता पशुप्रेरक एव विवक्षितः। नाम अत्र पशुप्रेरकः एव नियन्ता विवक्षितः वर्तते। एवं खलु। अतः तत्र वाहाः रथं वहन्ति इति अण्यन्तावस्थायां वाक्यम्। एवं खलु। तत्र वाहाः कर्तृभूताः, ण्यन्तावस्थायां तु सूतः वाहान् रथं वाहयति इति वाक्यं भविष्यति। यतोहि वाहानां नियन्त्रकः सूतः वर्तते, अतः तस्य कर्मत्वम्। अतः प्रयोजककर्ता सूतः, प्रयोज्यकर्ता वाहाः, येषां कर्मत्वं भवति। नाम नीवह्योर्न इति निषेधः न प्राप्यते इति भावः। अतः कर्मत्वमत्र भवत्येव प्रयोज्यकर्तुः। एवं खलु इति अस्ति विशेषः। अन्यथा वाहयति रथं वाहैः सूतः इति अनिष्टं भवति स्म। इष्टं तु अत्र वाहान् सूतः नाम प्रयोज्यकर्तरि अपि द्वितीया विभक्तिः भवति, कर्म प्रयोज्यकर्तृरपि कर्मत्वं भवतु इति एव इष्टं वर्तते। समीचीनं। ततः तत्र पुनः एकं वार्तिकं वर्तते। वार्तिकं वर्तते एवम्, आदिखाद्योर्न इति। तत्र आदिश्च खादिश्च, आदिखादी तयोः, आदिखाद्योः इति णिजन्तत्वेन पठितौ स्तः धातुः। व्याख्याता कथयति पश्यन्तु, अदभक्षणे खादृभक्षणे अनयोः अद् इत्यस्मात् णिज् इति प्रत्ययं कुर्मः यदि उपधः वृद्धौ आदि इति धातुः सम्पद्यते, णिजन्तः। एवमेव खाद् इत्येतस्मात् णिज् प्रत्ययं कुर्मः यदि तर्हि खादि इति धातुः सम्पद्यते। अतः कृतणिच्कयोः पाठः अत्र कृतः वर्तते, नीवह्योः इति कथयति व्याख्याता। अदभक्षणे खादृभक्षणे अनयोः प्रयोज्यकर्तुः कर्मत्वं न इति वक्तव्यम् इत्यर्थः। कथं प्राप्तिः इति कथयति, प्रत्यवसानार्थकत्वात् प्राप्तिः वा न वा, गतिबुद्धिप्रत्यवसानार्थ इत्युक्तं खलु। अतः प्रत्यवसानार्थकत्वात् तत्र प्राप्तिः भवति। उच्यते आदयति खादयति वेति, मूले उदाहरणं द्रष्टव्यम्। आदयति खादयति वान्नं बटुना इत्यस्ति। व्याख्याता कथयति, अत्ति खादति वा अन्नं बटुः इति अण्यन्तावस्थायां वाक्यम्। अत्र कर्ता बटुः, परन्तु अण्यन्तावस्थायां स एव प्रयोज्यकर्तृत्वं प्राप्नोति।
तं प्रेरयति इत्यर्थः। तर्हि आदयति अन्नं बटुना, अत्र कर्मत्वं प्राप्तं, तस्य निषेधः कृतः, परन्तु करणत्वमेव तस्य भवति। करणत्वात् तृतीया विभक्तिः भवति। करणत्वं च अस्माभिः अग्रे पठिष्यते, साधकतमं करणम्। एवमेव खादयति अन्नं बटुना। बटुः नाम माणवकः, एवं खलु। व्याख्याता अग्रे अग्रिमवार्तिकविषये कथयति। अग्रे वार्तिकम् अस्ति। भक्षेरहिंसार्थस्य न इत्यस्ति। सम्यक्। तत्र भक्षेः इति षष्ठ्यन्तं पदं भवति। अहिंसार्थस्य इत्यपि षष्ठ्यन्तं भवति। भक्षेः इत्यस्य एव विशेषणं भवति। न इति अव्ययं भवति। समीचीनं। तत्र न हिंसा अहिंसा। अहिंसा अर्थः यस्य, सः अहिंसार्थः तस्य, अहिंसार्थस्य नाम भक्षधातुः यदा अहिंसार्थकः भवति तदा तस्य अणौ विद्यमानः कर्ता अणौ कर्म न भवति इति भावः। एवं खलु। तदेव व्याख्याता कथयन्नस्ति अग्रे। अहिंसार्थकस्य भक्षधातोः प्रयोज्यकर्तुः कर्मत्वं न वक्तव्यं, कर्मत्वं न इति वक्तव्यम् इत्यर्थः। नाम कर्मत्वं न भवति इति। एवं खलु। इति अस्ति। अग्रे तत्र उदाहरणं पश्यामः। यद्यपि व्याख्यायां तु अस्ति विशेषः। तत्र भक्षयति अन्नं बटुना कथयिष्यति, अग्रे कथयिष्यति। व्याख्यायां काचित् चर्चा वर्तते, तामपि पठिष्यामः। अस्तु, तां चर्चामेव आदौ पठिष्यामः, तर्हि पश्चात् उदाहरणं पश्यामः। वार्तिकस्य अर्थस्तु ज्ञातः खलु। अहिंसार्थकः यदा भक्षधातुः भवति, भक्षधातुः हिंसार्थे अपि प्रयुज्यते, भक्षणार्थपरकः, तदा तत्र प्रयोज्यकर्तुः कर्मत्वं न भवति, तावदेव। अस्तु। अग्रे कथयति। ननु गतिबुद्धि इति सूत्रे अणौ कर्तुः णौ कर्मत्वम् उक्तम्। एवं खलु। अग्रे उदाहरणं दीयमानं वर्तते। भक्षयति अन्नं बटुना। भक्षयति इति कथम्? णिच् भवति, अतः एव भक्षयति इति प्रयोगः सिद्ध्यति, अन्यथा तु न सिद्ध्यति खलु। अन्यथा भक्षति इति स्यात्। एवं खलु। कथयति। ननु गतिबुद्धि सूत्रे अणौ कर्तुः णौ कर्मत्वम् इत्युक्तं। नाम अण्यन्तावस्थायां यः कर्ता सः कर्ता अण्यन्तावस्थायां कर्मत्वं सम्पद्यते इत्युक्तम्। एवं खलु। कथयति। भक्षधातुस्तु चुरादित्वात् नित्यं स्वार्थिकण्यन्तः। चुरादिगणे ये धातवः पठिताः तेभ्यः णिच् इति प्रत्ययः स्वार्थे भवति। एवं खलु। अतः स्वार्थिकण्यन्तः सः। तस्याणि कर्ता नास्त्येव। वा न वा? अणिपरतः तस्य कर्ता न भवत्येव। तस्य अणिकर्ता, क्षन्तव्यः, तस्य अणिकर्ता नाम न अणिः अणिः, अणुकर्ता अणिकर्ता, एवं खलु विग्रहः कृतः पूर्वं। नास्त्येव कथयति। अतस्तस्य कर्मत्वनिषेधः अनुपपन्नः। नाम तत्र स्वार्थे णिच् अस्ति सः, वा न वा? स्वार्थे णिच् अस्ति यदि भक्षयति इत्यत्र, तर्हि तस्य अण्यन्तावस्थायां किम् उक्तवान्? तस्य अणिकर्ता नास्त्येव। स्वार्थिकण्यन्तः खलु सः इति कृत्वा।
तत्र अणिकर्ता नाम सत्यं णिच् तत्र भवत्येव खलु, अतः अणिकर्ता कथं वा वक्तुं शक्यते? णिच् तु अस्ति एव तत्र। पठति, रामः पठति, देवः देवः हसति इत्यादिषु वाक्येषु तु पठति हसति इत्यादयः क्रियापदप्रयोगाः तत्र णिच् न श्रूयते, अतः अणिकर्ता तत्र भवति। अत्र तु णिच् अस्ति एव खलु कथिति, अतस्तस्य कर्मत्वनिषेधः अनुपपन्नः। अतः तत्र उदाहरणं यद् दास्यते, भक्षयति अन्नं बटुना, तत्र कर्मत्वनिषेधः कथं वा वक्तुं शक्यते? भक्षयति अन्नं बटुम् इत्येव खलु वक्तव्यम्। एवं खलु कथयति। अप्रसक्तत्वात् नाम कर्मत्वं न प्राप्नोति, अतः निषेधोऽपि कुतः इति भावः। नाम गतिबुद्धि इत्यादिसूत्रेण न प्राप्नोति इति भावः। एवं खलु कथयति। इति चेत् न तथा न वक्तव्यं। कुतः? अत एव निषेधः लिङ्गात् गतिबुद्धि इति सूत्रे अणिग्रहणेन हेतुमत एव विवक्षितत्वात्। प्रकृतेः हेतुमण्णिजेव प्रेरणार्थकः णिजेव अत्र विवक्षितः वर्तते, स्वार्थिकः णिच् तु नास्ति इत्युच्यते। णिच् च द्विविधः। चुरादिगणे विहितः यः सः स्वार्थिकः, हेतुमण्णिच् इत्यनेन विहितः यः सः प्रेरणार्थकः। अन्नं भक्षयति अर्थात् अन्नं खादति इत्यर्थः। अत्र प्रेरणार्थकः अपि भक्षयति इत्येव रूपे भेदः नास्ति। भक्षणं कारयति इति प्रेरणार्थे अपि तदेव, परन्तु रूपे भेदः नास्ति, परन्तु अर्थभेदः तत्र विवक्षया भवति। यथा चोरयति, दुष्टः चोरयति, अथवा चण्डः कश्चन नाम, कस्यचित् नाम राक्षसः, चण्डः द्रव्यं चोरयति, मुण्डश्चण्डेन द्रव्यं चोरयति, अर्थात् मुण्डः चण्डस्य माध्यमेन द्रव्यस्य चोरणं कारयति इति अर्थः। तत्र रूपे भेदः नास्ति। कुतः? स्वार्थनिजन्ते सत्यपि चोरयति इति भवति, तत्र प्रेरणार्थकनिजन्ते सत्यपि चोरयति इति भवति। अतः सन्दर्भानुसारं ज्ञातव्यम्, अत्र हेतुमण्यर्थो वा स्वार्थण्यर्थो वा इति। एवं खलु। अतः अत एव निषेधः लिङ्गात् नाम तत्र भक्षेरहिंसार्थस्य न इति निषेधः यः आरब्धः, एतेन निषेधेन एव अत्र ज्ञायते यत् तत्र गतिबुद्धि इति सूत्रे हेतुमण्णिजेव स्वीकर्तव्यः, स्वार्थनिच् तु न स्वीकर्तव्यः इति भावः। कथयति। एवञ्च हेतुमण्णिचि अनुत्पन्ने सति अण्यन्तभक्षिधातुवाच्यायां क्रियायां प्रति कर्तुः हेतुमण्यन्तवाच्यां क्रियां प्रति कर्मत्वम् इत्यर्थः पर्यवस्यति इति न दोषः। किं कथयति पुनः पश्यामः। एवञ्च हेतुमण्णिचि अनुत्पन्ने सति, हेतुमण्णिच् यदि उत्पन्नः न भवति अनुत्पन्ने सति अण्यन्तभक्षिधातुवाच्यां क्रियां प्रति, नाम अण्यन्तभक्षिधातुवाच्या या क्रिया वर्तते तां क्रियां प्रति हेतुमण्यन्तवाच्यां क्रियां प्रति, नाम हेतुमण्णिच् वाच्या या क्रिया वर्तते तां क्रियां प्रति कर्मत्वम् इत्यर्थः। नाम कर्मत्वं भवत्येव, कर्मत्वं पर्यवस्यति इति, नाम कर्मत्वम् अत्र सिद्ध्यति इति भावः। इति अस्ति अत्र अर्थः। उदाहरणे इतोपि विषयः स्पष्टीभविष्यति। भक्षयति अन्नं बटुनेति। व्याख्याता कथयति। चुरादिण्यन्तात् भक्षधातोः हेतुमण्णिचि
पूर्वणि पूर्वणेर्लोपे नाम अत्र स्वार्थनिजन्तादेव हेतुमण्णिजपि भवति तद्वयं चुरादिगणे पठिष्यामः। नैव अत्र क्वचित् णिजन्तप्रकरणे पठिष्यामः। हेतुमति चेति सूत्रपठनवेलायां चोरयति इति रूपं तत्र नाम आदौ स्वार्थनिच भवति। सत्यापपाशरूपवीणा इत्यादि सूत्रेण चूर्णचुरादिभ्यो णिचेवम् अस्ति खलु दीर्घं सूत्रं तेन स्वार्थनिच भवति। एवमेव भक्षधातोः अपि अत्र आदौ स्वार्थेणिच भवति भक्षी तदनन्तरं हेतुमण्णिच तस्यापि इ अवशिष्यते भक्षि इ इति भवति। कथयति पूर्वणेर्लोपे नाम णेर्णिट् इत्यनेन प्राक्तनः यः नाम प्रथमः यः स्वार्थेणिच विधिः तस्य लोपः भवति भक्षि इत्येव लभ्यते। कथयति हेतुमण्यन्तात्तिवादौ सति भक्षयति इति रूपम्। एवं खलु। एवञ्च भक्षयति अन्नं बटुः खादति इत्यर्थः। नाम बटुः अन्नं बटुः अन्नं भक्षयति इत्यत्र स्वार्थनिच वर्तते। कोऽर्थः? बटुः अन्नं खादति इति अर्थः। तं प्रेरयति इति ण्यन्तस्य अर्थः। नाम भक्षणक्रियायां बटुं प्रेरयति नाम खादनं कारयति इति ण्यन्तस्य भक्षयति इत्यस्य अर्थो भवति इति भावः। अतः तत्र माता वा कर्तृत्वेन अध्याहर्तुं शक्यः अथवा आचार्यो वा अध्याहर्तुं शक्यः। आचार्यः बटुना अन्नं भक्षयति इति। तर्हि अहिंसार्थः नाम हिंसा अत्र नास्ति। भक्षेरहिंसार्थस्य इत्युक्तं हिंसा अत्र नास्ति। सम्यक्। अतः प्रकृते बटुना अन्नं भक्षयति तदेव अहिंसार्थकः भक्षधातुः वर्तते इति कृत्वा प्रकृते अण्यन्तावस्थायां यः कर्ता भक्षयति अन्नं बटुः इत्यत्र बटुः सः अण्यन्तावस्थायां कर्मत्वं प्राप्नोति आदौ गतिबुद्धिप्रत्यवसानार्थ इत्यादि सूत्रेण परन्तु तस्य निषेधः अत्र उच्यते। कर्मत्वस्य बाधे सति तु तत्र बटोः कर्तृत्वं भवति। कर्तृत्वात् तत्र अनुक्तत्वात् तत्र तृतीया विभक्तिः भवति इति। एवं खलु। नाम बटुरूपस्य कर्तुः अनुक्तत्वात् कर्तृकरणयोस्तृतीया इति पठिष्यमाणेन सूत्रेण तृतीया विभक्तिः भवति। अतः आचार्यः अथवा देवदत्तः अथवा माता बटुना अन्नं भक्षयति इति एव तत्र प्रयोक्तव्यं। माता बटुम् अन्नं भक्षयति इति प्रयोक्तुं नैव शक्नुमः इति भावः। एवं खलु। अग्रे कथयति अहिंसार्थस्य किं नाम भक्षधातुः अहिंसार्थे एव प्रयुक्तः स्यात्। तर्हि उदाहरणं दत्तं प्रत्युदाहरणं दत्तं भक्षयति बलीवर्दान् सस्यम्। अत्र हिंसा वर्तते। नाम कश्चन जनः बलिवर्दानां माध्यमेन बलीवर्द नाम वृषभः बलीवर्दानां माध्यमेन सस्यं भक्षयति। क्षेत्रे उत्पन्नं वर्तते यत् सस्यं हरितावस्थायां यद् वर्तते तद् भक्षयति। सा हिंसा वर्तते। तत्र भक्षधातुः हिंसार्थपरः। यतोहि नाम एतादृशप्रसङ्गे इदं वाक्यं प्रयोक्तुं शक्यते। यथा क्षेत्रं मम नास्ति अन्यस्य कस्यचित् वर्तते। तेन महता श्रमेण सस्यानि तत्र उत्पादितानि। तेषु सस्येषु परिपक्वेषु जातेषु धान्यसङ्कलनं तेन करिष्यते येन परिवारस्य पोषणं भविष्यति।
परन्तु कश्चन आगत्य बलीवर्दानां माध्यमेन तत्र सस्यानां भक्षणं कारयति चेत् सा हिंसैव खलु। तत्समये भक्षधातोः हिंसार्थत्वं भजते इति। अतः हिंसार्थत्वे सति अत्र अण्यन्तावस्थायां विद्यमानाः कर्तारः कर्तृरूपाः बलीवर्दाः ये वर्तन्ते, अण्यन्तावस्थायां ते कर्मत्वं प्राप्नुवन्ति, कर्मत्वं भवन्त्येव। तत्र अहिंसार्थस्य न अहिंसार्थस्य इति निषेधात् प्रकृतहिंसार्थे गम्यमाने तत्र अहिंसार्थस्य प्रतिषेधो न अथ अहिंसार्थस्य न इति निषेधः न प्रवर्तते इति भावः। अतः बलीवर्दाः सस्यं भक्षयन्ति इति अण्यन्तावस्थायां बलीवर्दाः ये वर्तन्ते कर्तारः ते अण्यन्तावस्थायां कर्मत्वं प्राप्नुवन्त्येव इति भावः। व्याख्याता कथयति क्षेत्रे प्ररूढम् अलूनं सस्यम् इह विवक्षितं। नाम प्ररूढं यद् वृद्धं भवति, यस्य विकासः जातः भवति क्षेत्रे अर्थात् केदारे, तत्सस्यमत्र उच्यते। कथयति तस्य तदानीम् अन्तःप्रज्ञजीवत्वात् तद्भक्षणं हिंसैवेति भावः। एवं खलु। नाम अन्तःप्रज्ञजीवत्वात् पश्यन्तु, सस्येषु अपि जीवः भवति, अतः तद्भक्षणं हिंसा एव भवति इति उच्यते। सस्येषु अपि जीवः भवति खलु। अतः सस्यस्य यदा आयुषः निवृत्तिः जाता भवति, सस्यं परिपक्वं भवति, बीजानि परिपक्वरूपेण लब्धानि, तेषाम् उपयोगाय तु हिंसा न भवति। अथवा सस्य क्षुपविशेषस्य तादृशभागविशेषः यस्य भागविशेषस्य त्रोटनेन अथवा उपभोगेन तस्य सस्यस्य नाशः न जायते, पुनः तस्य संवर्धनमेव न भवति इति न जायेत, तदापि हिंसा न भवति। परं मूलतः एव तस्य नाशः, सा हिंसा। तस्य सस्यस्य सम्पन्ने तु आयुषि तस्य उपभोगः भक्षणम् इत्यादिकं हिंसा न भवति। कुतः? यतोहि तस्य आयुषः समाप्तौ, अधुना तत्र जीवः अस्ति चेदपि सः जीवः सुषुप्तावस्थायां भवति। एवं खलु। नाम यथा कोऽपि छागं हन्ति, कुक्कुटं हन्ति, तस्य तु पीडा भवति। सुषुप्तापन्नावस्थायां यः जीवः सः पीडां नानुभवति। तच्च सा च अवस्था तस्मिन् सस्य परिपक्वे जायते इत्यपि कश्चन पक्षः वर्तते। परन्तु सस्यं यदा वर्धमानं वर्तते तदा एव तस्य मूलतः एव नाशः, खादनं वा, तत्र तु हिंसा भवत्येव इति अभिप्रायः एतेन अत्र विवक्षितः वर्तते। समीचीनं। तत्र वृक्षेषु सस्येषु च जीवाः भवन्ति इति सत्यं। तर्हि कथं नाम अत्र अन्ये अपि विषयाः अत्र युक्ताः भवन्ति। केचन तर्हि मांसाहारिणः अत्र प्रतिपादयन्ति, भोः यथा जीवे नाम सस्येषु अपि जीवाः भवन्ति, अतः तत्रापि हिंसा अस्ति एव खलु। अतः भक्षणीयं तु अस्ति एव किमपि। अतः यथा भवद्भिः सस्यानि भुज्यन्ते, शाकाहारः क्रियते, सस्याहारः कर्तव्यः इति उक्त्वा तदनन्तरं तत्र मांसाहारः न कर्तव्यः इति यद् भवद्भिः उच्यते शाकाहारिभिः, तत्तु न युज्यते खलु। यतोहि भवन्तः हिंसया खादन्ति, वयमपि हिंसया खादामः इति चेत् सत्यं वृक्षेषु सस्येषु जीवाः भवन्ति, परन्तु सुषुप्तापन्नावस्थः
सुषुप्ता सुषुप्तावस्थापन्नः यः जीवः भवति सः पीडां नानुभवति इति न्यायदर्शनादिषु शास्त्रेषु अपि पदार्थ प्रपञ्चनवेलायाम् उच्यते, प्रतिपाद्यते प्राचीनन्याये। अतः सुषुप्तावस्थापन्नस्य जीवस्य पीडानुभवराहित्यात् तस्य उपभोगेन तत्र दोषः नास्ति अथवा हिंसा न भवति इत्युच्यते। आम्, वर्धमानं सस्यं यदस्ति तस्य मूलतः सर्वनाशः, सा तु हिंसा वक्तुं शक्या, तत्र तु विप्रतिपत्तिः नास्ति। परन्तु तत्रापि मतभेदः अस्ति। तत्रापि नाम तादृशे सस्ये अपि जीवः सुषुप्तावस्थापन्नः भवति। अतः तत्र हिंसा न भवति इति उच्यते कैश्चित्। सम्यक् भवतु। अत्रत्यः विषयः यः अस्ति सः तु अस्माभिः यथामति अवगत एव इति भावयामि। अधुना पुनः अत्र वार्तिकम् अस्ति। वार्तिकमित्थम् जल्पतिप्रभृतीनामुपसङ्ख्यानम् इत्यस्ति। एवं खलु? तत्र कारके इति अधिकारे एव इदमपि भवति। जल्पतिप्रभृति येषां, ते जल्पतिप्रभृतयः, तेषां जल्पतिप्रभृतीनां, तत्र जल्प, भाष इत्यादयः धातवः परिगण्यन्ते। अर्थः कः इति चेत् व्याख्याता कथयति, एतेषां नाम जल्पतिप्रभृतयः ये वर्तन्ते तेषां, जल्पतिप्रभृतीनां कथयति, अणौ अर्थात् अण्यन्तावस्थायां यः कर्ता सः अणौ कर्म स्यादिति वक्तव्यम् इत्यर्थः। तत्र जल्पयति भाषयति वेति, तत्र उदाहरणं प्रदत्तं खलु। मूले उदाहरणं पश्यामः। जल्पयति भाषयति वा धर्मं पुत्रं देवदत्तः इति। तत्र व्याख्याता कथयति धर्मम् इति शेषः। जल्पयति भाषयति वा धर्मं पुत्रं देवदत्तः। तर्हि अत्र अण्यन्तावस्थायां कथं वाक्यद्वयं तद्व्याख्याता कथयति। पुत्रः धर्मं जल्पति भाषते वा, पुत्रः धर्मं जल्पति अथवा पुत्रः धर्मं भाषते, एवं खलु। कथयति तं देवदत्तः प्रेरयति। अतः देवदत्तः पुत्रं धर्मं जल्पयति, देवदत्तः पुत्रं धर्मं भाषयति इति जल्पधातोः ण्यन्तावस्थायां जल्पयति, भाषधातोः ण्यन्तावस्थायां भाषयति इति प्रयोगः भवति। एवं खलु। व्याख्याता कथयति गत्यर्थादिषु अनन्तरभावाद् वचनम् इति। नाम गत्यादिषु अस्य नाम अन्तर्भावः नास्ति इति कृत्वा इदं वचनम् आरब्धम्। कथयति अग्रे न च शब्दनक्रियार्थत्वादेव सिद्धे वचनमिदं व्यर्थम् इति वाच्यम्। एवं खलु। पूर्वं किमुक्तं? क्षन्तव्यः गतिबुद्धिप्रत्यवसानार्थ शब्दकर्माकर्मकाणां शब्दकर्म इति उक्तं खलु। तत्र शब्दकर्मणः उदाहरणं दत्तं, वेदम् अध्यापयद्विधिम् इति खलु। अतः तद् कथयति नाम तेनैव अत्रापि अन्तर्भावः भवति, नाम शब्दकर्मत्वादेव अत्र अन्तर्भावः भवति इति न शङ्कनीयं। तदेव कथयति न च शब्दनक्रियार्थत्वादेव सिद्धे वचनम् इदं व्यर्थम् इति वाच्यं, नाम एवं न वक्तव्यम् इति। कुतः?
अत एव शब्दकर्माकर्मकाणाम् इत्यस्य शब्दः कर्मकारकं येषाम् इत्यर्थः। नाम एतद् वार्तिकारम्भसामर्थ्यादेव तत्र शब्दः किमुक्तम् अतएव शब्दकर्माकर्मकाणाम् इत्यस्य शब्दः कर्मकारकं येषां धातूनाम् अथवा धातूपात्तक्रियाणाम् इति अर्थः तत्र गृह्यते। नैव अवेदयत् एवं खलु। किं तत्र अस्ति उदाहरणं शब्दकर्मणः वेदम् अध्यापयत् विधिं। हरिः विधिं वेदम् अध्यापयत् इति अस्ति। वा न वा? तर्हि तत्र अध्यापयत् इत्यत्र अधि उपसर्गपूर्व इङ् यः धातु तस्य शब्दः कर्म भवति एवं खलु कथयति। इत्यस्य शब्दः कर्मकारकं येषाम् इत्यर्थात् कथयति। पुनः व्याख्यातम् अन्यथा वेदम् अध्यापयत् विधिम् इत्यसिद्धेः। वा न वा? अन्यथा वेदं विधिम् अध्यापयत् इत्यस्य सिद्धिः न स्यात् यदि शब्दः कर्मकारकं येषामिति अर्थः न स्वीक्रियेत एवं खलु इति एषः व्याख्याता कथयन् अस्ति। तत्त्वबोधनिकारः अत्र किमपि कथयति वा इति द्रष्टव्यम्। कथयति पश्यन्तु। न च जल्पतिभाषत्योः शब्दक्रियत्वेन गतिबुद्धि सूत्रेण एव सिद्धे उपसंख्यानमिदं व्यर्थमिति भ्रमितव्यं। नाम एतादृशः भ्रमः न कर्तव्यः। कुतः? शब्दकर्मणाम् इत्यस्य शब्दः कर्मकारकं येषाम् इत्यर्थात्। अन्यथा वेदम् अध्यापयद् विधिम् इत्यादेः असिद्धिप्रसङ्गात्। एवं पुत्रः यत्किञ्चित् विलपति तं विलापयतीत्याद्यप्यूह्यम् एवं। तर्हि अत्र शब्दः कर्म नास्ति इति भासते। जल्पति भाषयति वा धर्मं पुत्रं देवदत्तः। अत्र धर्मः कर्मरूपः वर्तते। यद्यपि धर्मस्य वाचने अपि शब्दः तत्र कारणं भवति। परन्तु वेदः नाम वेदाध्यापनवेलायां तु वेदः नाम साक्षात् शब्दः। वा न वा? अतः शब्दकर्म येषाम् इति अर्थः। नाम तत्र साक्षात् उच्चार्यमाणः शब्दः एव तत्र विवक्षितः वर्तते। जल्पति भाषयति वा धर्मं भाषयति वा धर्मं पुत्रं देवदत्त इत्यत्र जल्पति इत्यादीनां साक्षात् शब्दः एव कर्म अपेक्षितमिति नास्ति। तत्र धर्मः कर्मत्वेन वर्तते। तर्हि धर्मः यः वर्तते तत्र सः धर्मः वस्तुतः शब्दरूपः न। धर्मः तु एकस्य आचरणस्य विषयः भवति। वा न वा? अतः कृत्वा एव प्रकृते तादृशस्य धर्मस्य वाचनम् अथवा जल्पनम् अथवा भाषणं कारयति इति कृत्वा अत्र धर्मः शब्दरूपः न इति कृत्वा सूत्रेण प्राप्तिः न भवति इति कृत्वा एतद् वार्तिकम् आरब्धव्यम् इत्येव सर्वत्र व्याख्यातारः कथयन्तः सन्ति। भाष्येपि इदं परिगणितमेव। एवं खलु। अग्रे कथयति भाष्ये तु
के पुनर्जल्पति प्रभृतयः नाम जल्पतिप्रभृतयः धातवः के सन्ति जल्पति विलपति आभाषते इत्येव उक्तं नाम एते एव त्रयः वर्तन्ते परिगणनम् इत्येके नाम परिगणनं कर्तव्यमिति अन्ये कथयन्ति उदाहरणमात्रप्रदर्शनमित्यन्ये नाम भाष्ये इदं परिगणनं कृतं वर्तते त्रयाणां धातूनाम् इति केचन कथयन्ति नैव परिगणनं नास्ति इदं तु मात्रप्रदर्शनं वर्तते इति अन्ये कथयन्ति अतः अन्येपि अत्र जल्पतिप्रभृतिषु धातवः अन्तर्भावयितुं शक्यन्ते इति केचन कथयन्ति भवतु इति एतावान् विशेषः एतद् वार्तिकस्थः भवति अद्यतनपाठः अत्रैव उपसंह्रियते अग्रिमवार्तिकमादाय अग्रिमे पाठे उपस्थितः भविष्यामः मङ्गलं कुर्मः मुनित्रयीन् नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते एवञ्च कारकप्रकरणस्यास्य अस्माकं क्रमे एषः 11 पाठः सम्पन्नतां गतः नमः सर्वेभ्यः श्रोतृभ्यः।